यवान गृहीत्वा पहली सोपारी में सत्य और वसु देवा देवताओं स्मरण करिए। ओम सत्य वसुसंगनगाम विश्वे देवा विश्वेशां देवानां नान्दिमुखानां अद्य कर्तव्य प्रधान संकल्पोक्त कर्मांग सांकल्पिक नान्दी श्राद्धे भवद्भ्यां क्षणः क्रियताम् इति यवान निक्षिप्य प्राप्नुतां भवन्तो प्राप्नवामः। यवान गृहीत्वा गोत्राणां नान्दिमुखानां पितृ पितामह प्रपितामहानां सपत्नीकानां अद्य कर्तव्य प्रधान संकल्पोक्त कर्मांग सांकल्पिक नान्दी श्राद्धे भवद्भ्यां क्षणः क्रियताम् इति यवान निक्षिप्य तथा प्राप्नुतां भवन्तो प्राप्नवामः। यवान गृहीत्वा द्वितीय गोत्राणां मातृ मातामह प्रमातामह वृद्ध प्रमातामहानां सपत्नीकानां मध्य कर्तव्य प्रधान संकल्पोक्त कर्मांग सांकल्पिक नान्दी श्राद्धे भवद्भ्यां क्षणः क्रियताम् इति यवान निक्षिप्य ओम तथा प्राप्नुतां भवन्तो प्राप्नवामः। पाद्यदानं पाणिनि चमचे भरी राखिए। सत्यवसुसंगनगाः विश्वे देवाः नान्दिमुखाः इदं वः पाद्यं पादावनेचनं पादप्रक्षालनं गोत्राः पितृ पितामह प्रपितामहाः सपत्नीकाः इदं वः पाद्यं पादावनेचनं पादप्रक्षालनं द्वितीय गोत्राः नान्दिमुखाः मातामह प्रमातामह वृद्ध प्रमातामहाः सपत्नीकाः इदं वः पाद्यं पादावनेचनं पादप्रक्षालनं संकल्पः पाणिनि चमचे भरी राखिए। अद्य पूर्वोच्चारित सुपुण्यतिथौ सांकल्पिक विधिना नान्दी श्राद्धं करिष्ये। आसनदानं ओम सत्यवसुसंगनगाः विश्वे देवाः नान्दिमुखाः इदं वः आसनं सुखासनं गोत्राः नान्दिमुखाः पितृ पितामह प्रपितामहाः इदं वः आसनं सुखासनं द्वितीय गोत्राः नान्दिमुखाः मातामह वृद्ध प्रमातामह सपत्नीकाः इदं वः आसनं सुखासनं मन्त्रादिदानं सत्यवसुसंगनगाः विश्वे देवाः नान्दिमुखाः इदं वः गन्धाद्यर्चनं स्वाहा नमः। द्वितीय गोत्राः नान्दिमुखाः पितृपितामह प्रपितामहाः सपत्नीकाः इदं वः गन्धाद्यर्चनं स्वाहा नमः। द्वितीय गोत्राः नान्दिमुखाः मातामह प्रमातामह वृद्ध प्रमातामहाः सपत्नीकाः इदं वः गन्धाद्यर्चनं स्वाहा नमः। पाणिनि चमचे भरी राखिए। एक सिक्को पधरावजो। भोजन निष्क्रिय द्रव्य दानं सत्यवसुसंगनगाः विश्वे देवाः नान्दिमुखाः युग्म ब्राह्मण भोजन पर्याप्तमन्नं तन्निष्क्रिय भूतं किंचित् ऋणे दत्तम् अमृत रूपेण वः स्वाहा नमः। गोत्राः नान्दिमुखाः पितृपितामह प्रपितामहाः सपत्नीकाः युग्म ब्राह्मण भोजन पर्याप्तमन्नं तन्निष्क्रिय भूतं किंचित् ऋणे दत्तम् अमृत रूपेण वः स्वाहा नमः। द्वितीय गोत्राः नान्दिमुखाः मातामह प्रमातामह वृद्ध प्रमातामहाः सपत्नीकाः युग्म ब्राह्मण भोजन पर्याप्तमन्नं वा तन्निष्क्रिय भूतं किंचित् ऋणे दत्तम् अमृत रूपेण वः स्वाहा नमः। सक्षीरे यवमुदकदानं सत्यवसुसंगनगाः विश्वे देवाः नान्दिमुखाः प्रीयन्ताम् सक्षीरे यवमुदक सत्यवसुसंगनगाः विश्वे देवाः नान्दिमुखाः प्रीयन्ताम्। पहली सोपारी को उधराओ। गोत्राः नान्दिमुखाः पितृ पितामह प्रपितामहाः सपत्नीकाः प्रीयन्ताम्। द्वितीय गोत्राः मातामह प्रमातामह वृद्ध प्रमातामहाः सपत्नीकाः प्रीयन्ताम्। अगाड़ी રીતે માથ રાખી પિતૃઓ પાસે આશીર્વાદ માંગવાના। अघोराः पितरः सन्तो सन्त्वघोराः पितरः गोत्रं नो वर्धताम् दातारो नो विवर्धताम् दासनो विवर्धन्ताम् सन्ततिनो विवर्धताम् श्रद्धाजनो माव्यगमाम् श्रद्धादेयं जनो स्तोदेयं जनो बहु भवेत् अतिथिंश्च लभेमहि लभन्ता बोधितया याचितारश्च न सन्तो आशिष सत्याः सन्तो दक्षिणादान पाणिनि चमचे भरी राखिए। सत्यवसुसंगनगेभ्यो विश्वेभ्यो देवेभ्यो नान्दिमुखेभ्यः कृतस्य नान्दी श्राद्धस्य फलप्रतिष्ठा सिद्ध्यर्थं द्राक्ष आमलक यव मूल निष्क्रिय भूतां दक्षिणां दातुमहं गोत्रेभ्यो नान्दिमुखेभ्यः पितृपितामह प्रपितामहेभ्यः सपत्नीकेभ्यः कृतस्य नान्दी श्राद्धस्य फलप्रतिष्ठा सिद्ध्यर्थं द्राक्ष आमलक यव मूल निष्क्रिय भूतां दक्षिणां दातुमहं द्वितीय गोत्रेभ्यः नान्दिमुखेभ्यः मातामह प्रमातामह वृद्ध प्रमातामहेभ्यः सपत्नीकेभ्यः कृतस्य नान्दी श्राद्धस्य फलप्रतिष्ठा सिद्ध्यर्थं
द्राक्ष आमलकयो मूल निष्क्रिय भूतां दक्षिणां दातुमहमुत्सृजे नान्दी श्राद्धं सम्पन्नं सुसम्पन्नं विसर्जनं वाजे वाजेवत वाजिनो नोदने विप्रामृतार्थज्ञाः सिद्धवाः पदमादयद्वन्द्रप्ता जातपथिभिर्देवयानैः अनुव्रजनं आमा वाजस्य प्रसवो जगम्या देवी द्यावा पृथिवी विश्वरूपे आमा गन्धाभितरा मातरा चामा सोमामृतत्वेन गम्याता चमची परिराख्ये मया आचरितेऽस्मिन् साङ्कल्पिक नान्दिश्राद्धे न्यूनातिरिक्तयो विधिः सौपविष्ट ब्राह्मणानां वचनात् श्री नान्दिमुख प्रसादात् च सर्वः परिपूर्णोऽस्तु परिवार चमची परिराख्ये अनेन साङ्कल्पिक विधिना नान्दिश्राद्धेन नान्दिमुखाः पितरः प्रियन्ताम्